कलत्रं धनं पुत्र पौत्रादि सर्वं गृहं बांधव सर्वमेतद्धि जातम् मनश्चेन्न लग्नं गुरोरंघ्रि पत्नी ततः किं ततः किं ततः किं ततः किम् विदेशेषु मान्यः स्वदेशेषु धन्यः सदाचारवृत्तेषु मत्तो न चान्यः मनश्चेन्न लग्नं गुरोरङ्घ्रि पत्नी ततः किं ततः किं ततः किं ततः किम् यशो मे गतं दिक्षु दानप्रताप जगद्वस्तु सर्वं करे यत्प्रसादात् मनश्चेन लग्नं गुरोरङ्घ्रि पत्नी ततः किं ततः किं ततः किं ततः किम् स्वस्य देहेन कार्ये न देहे मनो वर्तते मे त्वनर्घे मनश्चेन लग्नं गुरोरङ्घ्रि पत्नी ततः किं ततः किं ततः किं ततः किम् गुरोरष्टकं यः पठेत् पुण्यदेहे यतिर्भूपतिर्ब्रह्मचारी च गेहि लभेद्वाञ्छितार्थं पदं ब्रह्मसंज्ञं गुरोरुक्तवाक्ये मनो यस्य लग्नम्।